तत्वसी ओम ओदे में द्यावा पृथ्वी ओता देवी सरस्वती ओतौम इंद्रश्च अग्निश्च कृमिं जम्भयातामिति ओम अस्येन्द्र कुमारस्य कृमिं धनपते जहि हता विश्वा अराणय उग्रेण वचसा मम ओम यो अक्षौ परिसर्वति यो नासे परिसर्वति ददां यो मध्यं गच्छति तं कृमिं जम्भयामसि ओम सरूपौ द्वौ विरूपौ द्वौ कृष्णौ द्वौ रोहितौ द्वौ प्रभुश्च पङ्कुरणश्च द्विधः कोपश्च ते हतः ओम ये त्रिमयः श्रुतिकक्षा ये कृष्णा श्रुतिबाहवः ये ते च विश्वरूपासान् कृमिं जम्भयामसि ओम उत्पलस्तात् सूर्य एक विश्वदृष्टो अदृष्टः दृष्टांश्च धन्यदृष्टांश्च सर्वाश्च प्रमृणन् कृमिः ओम येवा शासः कश्मशास एतत्कः श्रीपत्नीमुखः दृष्टश्च हन्यतां कृमिदुतान् दृष्टश्च हन्यताम् ओम हतो ये वाशः कृमीणां हतो नदनिमोत सर्वान्निमश्करकरं जुषदा कल्पाम् इव ओम विशेषाणां कृमिकुदं कृमिं सारङ्गवर्णनं क्षणं यस्य दृष्टिरतिदृष्टां यच्छिरः ओम अत्रिवद्वः कृमिमयो हन्मिकणवज्जमदग्निवत् अगस्त्यस्य ब्रह्मणा सम्पिनमश्वयं कृमीन् ओम हतो राजा कृमीणां तेषां सपर्तिहर्हतः हतो हतमाता कृमी हतभ्राता हतस्वसा ओम हतासो हस्य वेशसो हतासः परिवेशसः अतो ये शुल्लका इव सर्वे ते कृमयो हतः सर्वेषां च कृमीणां सर्वासां च कृमीणां भिनद्मिश्चश्मना शिरोदहां यज्ञिनां मुखम् ओम सविता प्रसवानां अधिपतिः समावतु अस्मिन् ब्रह्मण्यस्मिन् कर्मण्यस्यां पुरोधायामस्यां प्रतिष्ठायामस्यां चित्तस्यामस्यामापूर्त्यामस्यामशिष्यस्यां देवहूत्यां स्वाहा स्वाहा ओम अग्निर्वनस्पतीनामधिपतिः समावतु अस्मिन् ब्रह्मण्यस्मिन् कर्मण्यस्यां पुरोधायामस्यां प्रतिष्ठायामस्यां चित्त्यामस्यामापूर्त्यामस्यामाशिष्यस्यां देवहूत्यां स्वाहा ओम द्यावा पृथ्वी रात्रिणामधिपत्नीमेवावताम् अस्मिन् ब्रह्मण्यस्मिन् कर्मण्यस्यां पुरोधायामस्यां प्रतिष्ठायामस्यां चित्तस्यामस्यामापूर्त्यामस्यामाशिष्यस्यां देवहूत्यां स्वाहा वरुणोपामधिपतिः समावतु अस्मिन् ब्रह्मण्यस्मिन् कर्मण्यस्यां पुरोधायामस्यां प्रतिष्ठायामस्यां चित्तस्यामस्यामापूर्त्यामस्यामाशिष्यस्यां देवहूत्यां स्वाहा ओम मित्रावरुणो वृष्ट्याधिपतिः मौमावताम् अस्मिन् ब्रह्मण्यस्मिन् कर्मण्यस्यां पुरोधायामस्यां प्रतिष्ठायामस्यां चित्तस्यामापूर्त्यामस्यामाशिष्यस्यां देवहूत्यां स्वाहा चित्तस्यामस्यामापूर्त्यामस्यामाशिष्यस्यां देवहूत्यां स्वाहा ओम सोमो वीरुधामधिपतिः समावतु अस्मिन् ब्रह्मण्यस्मिन् कर्मण्यस्यां पुरोधायामस्यां प्रतिष्ठायामस्यां चित्तस्यामस्यामापूर्त्यामस्यामाशिष्यस्यां देवहूत्यां स्वाहा ओम वायुरन्तरिक्षस्याधिपतिः समावतु अस्मिन् ब्रह्मण्यस्मिन् कर्मण्यस्यां पुरोधायामस्यां प्रतिष्ठायामस्यां चित्तस्यामस्यामापूर्त्यामस्यामाशिष्यस्यां देवहूत्यां स्वाहा ओम सूर्यश्चक्षुषामधिपतिः समावतु अस्मिन् ब्रह्मण्यस्मिन् कर्मण्यस्यां पुरोधायामस्यां प्रतिष्ठायामस्यां चित्तस्यामस्यामापूर्त्यामस्यामाशिष्यस्यां देवहूत्यां स्वाहा चंद्रमा नक्षत्राणामधिपतिः समावतु अस्मिन् ब्रह्मण्यस्मिन् कर्मण्यस्यां पुरोधायामस्यां प्रतिष्ठायामस्यां चित्तस्यामापूर्त्यामस्यामाशिष्यस्यां देवहूत्यां स्वाहा इंद्रो दिवोऽधिपतिः समावतु अस्मिन् ब्रह्मण्यस्मिन् कर्मण्यस्यां पुरोधायामस्यां प्रतिष्ठायामस्यां चित्तस्यामापूर्त्यामस्यामाशिष्यस्यां देवहूत्यां स्वाहा ओम अर्हां पिता पशूनामधिपतिः समावतु
अस्मिन् ब्रह्मण्यस्मिन् कर्मण्यस्यां पुरोधायामस्यां प्रतिष्ठायामस्यां चित्त्यामस्यामापूत्यामस्यामा शिष्यस्यां देवहूत्यां स्वाहा। मृत्युप्रजानामधिपतिः समावतु। अस्मिन् ब्रह्मण्यस्मिन् कर्मण्यस्यां पुरोधायामस्यां प्रतिष्ठायामस्यां चित्त्यामस्यामापूत्यामस्यामा शिष्यस्यां देवहूत्यां स्वाहा। ओम यमः पितॄणामधिपतिः समावतु। अस्मिन् ब्रह्मण्यस्मिन् कर्मण्यस्यां पुरोधायामस्यां प्रतिष्ठायामस्यां चित्त्यामस्यामापूत्यामस्यामा शिष्यस्यां देवहूत्यां स्वाहा। ओम पितरः परिवेमावन्तु। अस्मिन् ब्रह्मण्यस्मिन् कर्मण्यस्यां पुरोधायामस्यां प्रतिष्ठायामस्यां चित्त्यामस्यामापूत्यामस्यामा शिष्यस्यां देवहूत्यां स्वाहा। ओम तथा परिवेमावन्तु। अस्मिन् ब्रह्मण्यस्मिन् कर्मण्यस्यां पुरोधायामस्यां प्रतिष्ठायामस्यां चित्त्यामस्यामापूत्यामस्यामा शिष्यस्यां देवहूत्यां स्वाहा। ओम तत्सतामहस्तेमावन्तु। अस्मिन् ब्रह्मण्यस्मिन् कर्मण्यस्यां पुरोधायामस्यां प्रतिष्ठायामस्यां चित्त्यामस्यामापूत्यामस्यामा शिष्यस्यां देवहूत्यां स्वाहा। ओम पर्वतादिगो येन रङ्गादङ्गात् समावृतं शेको गर्भस्य रेतोरासरौ पर्णमिवादधात्। ओम यथेयं पृथिवी महीभूतानां गर्भमादधे एवा दधामि ते गर्भं तस्मै पावसे।